पादारविन्दशतकम् महिं न बन्धानं मदनगरिबन्धिप्रणयिनी प्रभुर्निर्नेतुं ते भवति यदमानोऽपि कदमः ददाभि श्रीकाञ्ची विकृतिरसिके गोपीमनसः विभागस्त्वत्पादस्तुतिविधिषु जल्पागयति मां कलग्राही पौरन्दरपुरवनी पल्लवरुचां कृतप्रादं यानाम् अरुणमकसाम् आदिमगुरुः समिन्दे बन्धुः स्तबक सगयुत्वा दिशि दिशि प्रसर्पन् कामाक्ष्याः चरणकिरणानाम् अरुणिमा मरालीनां यानाभ्यसनकलना मूलगुरवे दरिद्राणां त्राण व्यधिकरसुरोद्यान दरवे धमस्काण्डप्रौढी प्रकटनतिरस्कारपडवे जनोऽयं कामाक्ष्याः चरलनलिनाय स्पृकयते वहन्ति सैन्दूरीं सरणिमवनम्र अमरपुरी पुरन्त्री सीमन्ते कविकमलबालार्क सुषमा त्रयी सीमन्दिन्याः स्तनदडनिचोलारुणपटी विभान्ति कामाक्ष्याः पतनलिनगान्धिर्विजयते प्रणम्नीभूतस्य प्रणयकलहत्रस्तमनसः स्मराराधे चूडावियति गृहमेदि हिमकरः ययो शान्त्यां गान्धिं वगति सुषमाभिचरणयोः दयोर्मेघामाक्ष्या हृदयमबतन्त्रं विहरताम् ययो पीडायन्ते विबुधमुकुडीनां पडलिका ययो सौदायन्ते स्वयमुदयबाजो वनिदयः ययोर्दासायन्ते सरसिजभवाद्यासरणयोः दयोर्मेघामाक्ष्या दिनमनुवरीवर्धुहृदयं नयन्ति सङ्कोसं सरसिजरुचं दिक्परिचरे सृजन्ति लौहित्यं नखकिरणसन्द्रार्तकसिता कवीन्द्राणां कृत्कैरव विकसन उद्योगजननी स्फुरन्ति कामाक्ष्याः चरणरुचिसन्त्या विजयते वीरावैर्मञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्तादानं रे पुरविजयिनी स्वेरवदने वयस्येव प्रौढा शिथिलयदि या प्रेमकलह प्ररोहं कामाक्ष्याः चरणयुगली सा विजयते सुबर्वस्त्रीलोलालः परिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणधरणी ज्योतिररुणैः कृतं गान्त्यं गोभिः विसुरुमरमरन्दैः सरसिजैः विदत्ते कामाक्ष्याः सकलयुगलं बन्धुपदवीं रससंसर्गेऽपि
स्थितमरसजामेव हृदये परं रक्तत्वेन स्थितमभिविरक्तैक शरणम् अलभ्यं मन्दानां तददपि सदा मन्दगदितां विदत्ते कामाक्ष्याः चरणयुगम् आचर्यलकरी जडालामाञ्जीरस्फुरदरुणरत्नांशु निकरैः निषीदन्ती मध्ये न करुशिरजी काङ्गवयसां जगत्राणं कर्तुं जननि मम कामाक्षि नियतं दभचर्यां तत्ते दभचरणपादोज युगलं तुलाकोटिध्वन्त्व क्वनिदपनिदाभिदिवससः विनम्रं कामाक्षी विसृमरमकपाडलितयोः क्षणं विन्यासेन शपितदमसोर्मे ललितयोः पुनीयान्मूर्तानां पुरकरपुरन्त्री शरणयोः भवानी दृह्येतां भवनि बिडिदेभ्यो मम मुहुः तमो व्योमोहेभ्यः तव जननि कामाक्षि शरणौ ययो लाक्षाबिन्दुस्फुरणधरणान् दुर्जडिजडा कुटीराकोशोनाङ्गं भगदिव बुरेनाङ्ग कलिका भवित्री गुर्युर्नग पददलभुव पाडलरुचः पराकास्ते पाप प्रशमनदुरीना परशिवे खनं लप्तुं येषां निजशिरसि कामाक्षि विवशा बलन्दो व्यादन्वन्ति अहमहमिहां वासवमुखाः बलाकामालाभिः नगरुषिमयीभिः परिवृते विनम्रस्वर्णारी विकचकच कालाम्बुदकुले स्फुरन्दः कामाक्षी स्फुटदलितबन्धूकसुहृदः तटिल्लेखायन्ते तव चरणपादोज किरणाः सरगत्सत्वेशक प्रसुरमरसरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजनमूर्तान् मदिकं कदङ्कारं मातः कदय पदपद्मस्तवसतां नतानां कामाक्षी प्रकटयति कैवल्य चरणीं जबालक्ष्मी सोनक जनित परमज्ञाननलिनी विकासव्यासङ्गः विपलित जगज्जाट्य करिमा मनपूर्वाद्रिं मे तिलकयदु कामाक्षिदरशां दमस्काण्डद्रोही तव चरणपादो जरमनः नमस्गुर्मप्रेङ्मुन् मणिकडगनीलोद्बलमखः भयोदौरिङ्गद्भिः नखकिरणबेनैर्धवलिते स्फुटं गुर्वाणाय प्रबलचलदौर्वानलसिका विदर्कं कामाक्ष्याका सददमरुनिम्ने चरणयोः
शिवे पाशायेताम् अलगुणिदमक्कूबगुहरे दिनाधीशायेतां मम हृदयपादोज विपिने नपो मासायेतां सरसकवितारीदिसरिति त्वदीयौ कामाक्षि प्रसुरकिरणौ देवि चरणौ निशक्तं श्रुध्यन्ते नयनमिव सदृशवृद्धरुचिरैः समैर्जुष्टं शुद्धैर् अधरमिव रम्यैर्द्विजकनैः शिवे वक्षो जन्मद्विदयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षि प्रणतचरणं नौमि चरणं नमस्या संझज्जन् नमुचि परिबन्धि प्रणयिनी निसर्गप्रेङ्कोलत् कुरलकुलहालाहि शबले नखच्छाय दुक्तोदधि वयसि देवैतृमरुषां प्रचारं कामाक्षि प्रसुरयदि पादाब्ज सुषमा कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिबन्धी प्रियतमे शनाते कामाक्षि त्रिभुवनपरिदाबहरणे पटीयां संलप्स्ये पदकमलसेवामृतरसम् ययो सान्त्यं रोषिः सददमरुणिम्ने स्पृकयते ययो सान्त्रिगान्धिः परिपदति दृष्ट्वा नखरुचिं ययो भागोत्रेगं बिबडिशति भक्त्या किशलयं मृदिं न कामाक्ष्या मनसि चरणौ दौदनुमहे जगन्नेतं नेतं परमिति परित्यज्ययदिभिः कुशाक्रियस्वान्तैः कुशलदिशनैः सहस्रशरणौ कवेश्यं कामाक्षि ध्रुवमकृतगानां गिरिसुते किरामैदम्बर्यं तव चरणय पद्मं विजयते कृतस्नानं शास्त्रामृत सरसि कामाक्षि निधरां ददानं वैचद्यं कलिधरसमानन्द सुदया अलङ्कारं भूमेः मुनिजनमनचिन्मयमगाः भयो देहे अन्दस्त्वं तव चरणरत्नं मृगयते मनोकेहे मोहोद्भवति मिरपूर्णे मम मुकुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विदत्तां कामाक्षि प्रसृमर तमो वञ्जनसनग क्षणार्धं सान्निध्यं चरणमणिदीपा जननि ते कवीनां सेदोवन् नगररुचि संवर्गि विबुध स्वरन्दी श्रोधावत् पडुमुखरिदं हंसकरवैः दिनारम्भश्रीवन् नियतमरुणच्छायसुभगं मदन्तकामाक्ष्याः स्फुरतु पदपङ्केरुगयुगम् सदा किं संपर्कात् प्रकृतिकठिनैर्नाहिमकुटैः तडैर्निर्हारात्रेः
अधिगमनुना योगी मनसा विभिन्ने सम्मोहं शिशिरयदि भक्तानभितृषाम् अदृश्यं कामाक्षि प्रकटयति ते पादयुगलं पवित्राभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षि प्रसममभिभूतैः ससकिदैः प्रवालैरम्भोजैरभिसवनवासव्रतदशाः सदैवारभ्यन्ते परिचरिजनानात् विजगणैः शिरादृश्या हंसैः कथमपि सदा हंससुलभं निरस्यन्ति जाट्यं नियतजडमत्यैक शरणम् अदोषव्याशङ्गा सततमभिदोषाब्धिमलिनं वयोजं कामाक्ष्याः परिहसति पादाब्ज युगली सुराणामानन्द प्रबलनदया मण्डनदया नकेन्दुज्योत्स्नाभिः विसृमरदमकण्डनदया वयोजस्त्रीवेश व्रदददया दच्चरणयोः विलासः कामाक्षी प्रकटयति नैषा करदशाम् सिद्धिं नागान्धीनां नगरजनुषां पादललिन चवीनां शोनिम्ना दव जननि कामाक्षि नमने लबन्धे मन्दार क्रदिदनवबन्धुहलकुसुम स्रजां सामीसीन्यं सुरवरपुरन्त्री कशपराः स्फुरन्मध्ये शुद्धे नखकिरणदुक्ताप्तिभयसां वहन्नब्जं शग्रं तरमभिसलोकात्मगदया श्रिदो मास्यं कुं रूपं श्रियमभिददानो निरुपमां त्रिधामा कामाक्ष्याः पदनलिननामा विजयते नगश्री सन्नत्त स्तबगनिशिदस्वैचकिरणैः पिशङ्गै कामाक्षी प्रकटितलसत्पल्लवरुचिः सदां गम्यशङ्के सकलफलदादासुरदरुः त्वदीयपादोऽयं दुहिनगिरिराजन्य दनये वषड्घुर्वन् माञ्जीरज कलकलैः कर्मलकरी कविंषि प्रोद्दण्डं ज्वलति परमञ्जान दहने महीयान् कामाक्षि स्फुटमगसि जोहोदिसुधियां मनोवेद्यामादस्तव चरणयज्ञा गिरिसुदे महामन्त्रं किञ्चिन् मणिकडगनादैर्मृदजबन् क्षिबन् दिक्षु स्वच्छं नकरुषिमयं पास्मणरजः नदानां कामाक्षी प्रकृतिपडुरच्चाट्य ममता पिशासीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम् उदिते पोतेन्दौ दमसि निरदां जग्मुषि दशां दरिद्रां कामाक्षी प्रकटमनुरागं विदधति सिदेनाचात्याङ्गं नगरुषिपडे नाङ्क्रियुगली पुरन्त्री ते मादक स्वयमभिसरत्येव हृदयम् दिनारम्भः सम्पन् नलिनविपिनानामभिनवो विकासो वासन्तक सुखविपिकलोकस्य नियतः प्रदोक्ष कामाक्षी
प्रकटपरमज्ञानशशिनः सखास्ति त्वत्पादस्मरणमहिमा शैलतनये त्रिदच्छायं नित्यं सरसिरुगमैत्रीपरिचितं निदानं दीप्तीनां निखिलजगतां बोधजनकं मुषुक्षूणां मार्ग प्रणदपडु कामाक्षि पदवी पदं ते पादङ्गी परिकलयदे पर्वतसुते शनैस्तीर्त्वा मोकां बुधिमदसमारोढु मनसः क्रमात् कैवल्याख्यां सुकृति सुलभां सौदवलपीं लभन्ते निःश्रेणीमिव जडिति कामाक्षि शरणं पुरचर्याभिस्ते पुरमदनसीमन्दिनि जनाः प्रचण्डार्तिक्षोभ प्रमदनकृते प्रादिपरसित् प्रवागप्रोत्तण्डे करणजलदाय प्रणमताम् प्रदीपाय प्रौढे भवदमसि कामाक्षि शरण प्रसादौन्मुख्याय स्पृगयदि जनोऽयं जननि ते मरुद्भिः संसेव्या सददमभि साञ्चल्यरहिता सदारुण्यं यान्ति परिणतिदरिद्रान् सुषमा गुणात्कर्षान् मञ्जीरजकलकलैः दर्जनपडुः प्रवालं कामाक्ष्याः परिहसति पादाब्ज युगली जगद्रक्षा दक्षा सलजरुचि शिक्षा पडुधरा सुरैनम्या रम्या सददमभिगम्या पुदजनैः त्वयि लीलालोल सुदिषु सुरबालातिमुकुटी तडिसी मादामा दव जननि कामाक्षि पदयोः हिरां दूरौ शोरौ जडिमदिमिराणां कृतजगत् परित्राणौ शोणौ मुनिहृदयलीलैक्य निपुणौ नगैस्मेरौ सारौ निगमवशसां खण्डितभव ग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये अविश्रान्तं भङ्गं यदपि कलयन् यावकमयं निरस्यन् कामाक्षि प्रणमनजुषां भङ्गमहिलं तुलाकोटिध्वन्त्वं तददभिष कच्छन्नदु अदुलतां हिरामार्गं पादो गिरिवरसुदे लङ्कयदि ते प्रवालं सव्रीडं विपिन विभरे बेभयदि वा स्फुरल्लीलं पालातपम् अधिगबालं दददिया ऋषिं शान्त्यां वन्त्यां विरसयदि या वर्धयदुषा शिवं मे कामाक्ष्यागां पदनलिनपाडल्य लगरी किरञ्जोत्स्नारीतिं नगमुगरुषा हंसमनसां विदन्वानप्रीतिं विकसदरुणाम्बोरुगरुचिः प्रकाशश्रीपादस्तव जननि कामाक्षि धनुते शरत्कालप्रौढीं शशिशकलचूडप्रियतमे महाङ्कुरस्मेरत्
द्युति विदधि गङ्गां वसिसुखं कृतज्ञानं ज्ञानामृतम् अमलमास्वाद्य नियतं भुदञ्जन्माञ्जीर स्फुरणमणिदीपे मम मनः मनोज्ञे कामाक्ष्याकां चरणमणिकर्म्ये विहरताम् भवां बोधौ नौकां जडिम विपिने पावकशिखां प्रण प्रणमे व्रणमेन्द्रादीनामधिमुगुडम् उद्धंस कलिकां जगत्तापज्योत्स्नाम् अकृतकवच पञ्जरपुडे सुगस्त्रीं कामाक्ष्याः मनसि कलये पादयुगलीं परात्मप्राकाश्य प्रतिफलन सुञ्जु प्रणमदां मनोज्ञत्वत्पादो मणिमुकुरमुत्रां कलयते यदीयां कामाक्षी प्रकृतिमसृणा शोधकदशां विधातुं चेष्टन्ते वलरिभुवधूढी कचपराः अभिश्रान्तं दृष्टन् अकृतकवशकन्दरपुटी कुडीरान्तप्रौढं न करुषि सडालिं प्रकटयन् प्रचण्डं कण्ठत्वं नयतु मम कामाक्षिदरसा तमो वेदण्डेन्द्रं तव चरणगण्डीरवपदिः पुरस्तात् कामाक्षी प्रसुररसमाखण्डलपुरी पुरन्त्रीणां लास्यं धवललितमालोक्य शनकैः नगस्पि श्रीभिस्मेरा बहुविधनुते नूपुररवैः समत्कृत्या शङ्के शरणयुगली चाडुरसनाः सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निशित्ता मारारेः मुकुडशशिरेखा हिमजलैः स्फुरन्ति कामाक्षी स्फुटरुचिमये पल्लवसये दवा दत्ते मैत्रीं पदिगसुदृशा पादयुगली नदानां संवत्तेः अनवरदमाकर्षणजबः प्ररोहत् संसार प्रसरकरिमस्तम्भनजबः त्वदीय कामाक्षी स्मरहर मनो मोहनपजबः पटीयान्नपायात् पदनलिनमञ्जीर निनदः विदन् वीदानादे मम शिरसि कामाक्षि कृपया पदाम्बोजस्न्यासं पशुपरिपृढप्राणदयिते विबन्धो यन्मूत्रां प्रकटमुपकम्बापरिशरं तृषाणानन्त्यन्ते नलिनभवनारायणमुखाः प्रणामोत्यद्बृन्दारक मुकुटमन्दारकलिका विलोलल्लोलम्ब प्रकरमय धूम प्रशुरिमां प्रदीप्तपादाब्ज द्युतिविदधि पाडल्यलकरी कृशानुकामाक्ष्या मम दहतु संसार विपिनम् वलक्षश्रीरुक्षाधिप शिशुसदृशैः धवनगैः जिगृक्षुर्दक्षत्वं
सरसिरुगभिक्षुत्व करणे क्षणान्मे कामाक्षि क्षपित भव संक्षोभकरिमा वसो वैक्षन् सक्षण्यं चरणयुगली भक्ष्मलयतात्